श्रीमात्रे नमः। उमासहस्रं षोडशस्तबकः। महो विहतमोहं महेशमहिलायाः स्मितं वितनुतान्मे गृहेषु महमग्र्यम् इयद्बहुलगोलं जगल्लघुदधाना पितामहमुखैरप्यखण्डितविधाना अदुष्टचरितेभ्यः शुभान्यभिदधाना कुलानि मलिनानां हतानि विदधाना दुकूलमरुणां शुप्रभं परिदधाना हरस्य रजतादृक्षितिशितुरधीना मुनीन्द्रकृततन्त्रप्रसिद्धबहुदाना उमाबलमलं नस्तनोत्वतुलमाना निरस्तविषयां यद् दधाति मतिकीलां समस्तजगदीशे धृतिस्तव मतेयं श्रुता प्रवनचित्तं स्मृता नरमपापं धृता हृदि विधत्से गतस्वपरभावम् अहं मतितटीन्यः सतामवनिमूलं त्वमेव किल सेयं महर्षिरमनोक्तिः अहं मतिलतायास्त्वयीश वधुकन्दे स्थितोऽम्भभुवनस्य प्रविन्दति रहस्यं यदेतदखिलाम्भप्रसिद्धमिव दृश्यं तवैव किल जालं गतो भणति मूलं प्रपश्यसि पराचि जगद्विविधभेदं स्वतः किमपि नान्यत् प्रतीचि पुरतस्ते स्तुता भवसि शश्वत् स्मृता च भजने त्वं धृता भवसि योगे तथा भवसि बोधे स्तुता दिशसि कामं स्मृता हरसि पापं धृतास्यधिकशक्त्यै तथा भवसि मुक्त्यै विशुध्यति यताशी प्रमाद्यति न शुद्धः प्रमादरहितस्य स्फुटे लससि कञ्जे स्फुटं यदि सरोजं नटीव पटुनाट्यं करोषि यत बुद्धेर्जगज्जननि शीर्षे शिरोगतमिदं नः प्रफुल्लमयि पद्मम् अनल्पमकरन्दं त्वमम्ब भवभृङ्गी सरोजमतदन्ती पिबाम्बमकरन्दं महामधुकरित्वं भजेर्मदममन्दम् अमङ्गलमितः प्राग् मयेश वधुभुक्तम् इतः परममेये सुखान्यनुभवत्वम् अहं कृतिवशान्मे चिदीश्वरि पराभूत् तवाभवदिदानीं ममास्ति न विभुत्वं यदा भवदीयं मे तदा स्वभवदार्तिं भवेश्वरि भवन्ति भुनक्तुषमिदानीं करोत्वियमहन्ता विवादमधुनापि तथापि पुरतस्ते महेश्वरि विवीर्या इयञ्च तव बुद्धेर्यतो भवति वृत्तिः इमामपि कुरु स्वां क्षमावति विरोषा सुधाब्धिरिह मत्तस्तरङ्गशतमाली चिदभ्रपुरमत्र प्रभापदमदभ्रं कुरु त्वमिदमेकं निजालयशतेषु सवित्रिविहरास्मिन् यथेष्टमयि देहे कुमारललितानां कृतिर्गणपतीया करोतु मुदमेष कपर्धिदयितायाः। इति श्री भगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे षोडशस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षी।